एवम् इदानीं अन्तिमः श्लोकः वर्तते, सः समापयिष्यते। तदनन्तरम् आरम्भात् नाम पठने वा अथवा कुत्रचित् श्लोकानाम् अवगमने वा भवतां सन्देहादिकम् अस्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति। तदनन्तरम् अग्रिमे सोमवासरे पाणिनीयशिक्षायाः परीक्षा भवतु इति चिन्तनमेव भवतां सर्वेषां सम्मतिः अस्ति तर्हि भवताम् अध्ययनार्थम् अयं समयः पर्याप्तो भवति इति भवतां चिन्तनमस्ति तर्हि तस्मिन् दिने कुर्मः। नो चेत् वयं कदापि द्रष्टुं शक्नुमः। कदापि इत्युक्ते जीवनस्य अन्तिमे क्षणे इति नास्ति, यावत् शक्ति किञ्चित् समीपे एव काले। मया चिन्तितं सप्ताहः पर्याप्तः इति। यदि भवद्भिः इतोपि अधिकः समयः अपेक्षते इति चिन्त्यते तर्हि भवन्तः इतोपि समयं स्वीकर्तुं शक्नुवन्ति, परन्तु सर्वेषां सम्मतिः भवेत् एकस्मिन् दिनाङ्के। तदा वयं तस्मिन् दिनाङ्के एकां लघ्वीं परीक्षां कुर्मः इति चिन्तनमस्ति। तस्यां परीक्षायां नाम एकस्य अङ्कस्य प्रश्नाः 10 भवन्ति, चतुर्णाम् अङ्कानां प्रश्नाः नाम 5 अङ्कानां प्रश्नाः 4 भवन्ति, 5 अङ्कानां श्लोकाः भवन्ति। नाम 4 श्लोकाः, एकैकस्य श्लोकस्य अर्थः लेखनीयः, एवं तस्य भावोऽपि लेखनीयः। तत्र लेखने यदि भवन्तः संस्कृतेन लिखन्ति तर्हि अत्यन्तं शोभनं। यदि संस्कृतेन लेखितुं न शक्नुवन्ति इति चिन्तयन्ति, आङ्ग्लभाषया वा अथवा हिन्दीभाषया वा भवन्तः लेखितुं शक्नुवन्ति। परन्तु विषयप्रतिपादनं यावत् शक्ति सम्यक् भवेत्। नाम यस्यां भाषायां भवन्तः स्वकीयम् अभिप्रायं स्पष्टं कर्तुं शक्नुवन्ति तस्यां भाषायां लिखन्तु। यदि तत् संस्कृतं भवति चेत् अत्यन्तं शोभनं। संस्कृतं नास्ति चेदपि चिन्ता नास्ति। अत्र अस्याः कक्षायाः मूलोद्देश्यं तावत् पाणिनीयशिक्षायाः अवगमः भवेदित्येव। अतः भवन्तः यस्यां भाषायां स्वकीयम् अभिप्रायं सर्वं सम्पूर्णं वक्तुं शक्नुवन्ति तस्यां भाषायां लेखितुं शक्नुवन्ति। अवगतं वा? अत्र शिक्षायां 6 श्लोकाः सन्ति। अत्र 6 श्लोकेषु नाम 4 श्लोकाः दीयन्ते। तेषां 4 श्लोकाः नाम श्लोकाः सम्पूर्णतया न दीयते, तदपि वक्तव्यं। श्लोकस्य आदिमं पदम् अन्त्यं च पदं दीयते, मध्ये भवद्भिः पूरणीयं, तेन सह तस्य भावोऽपि लेखनीयः। अवगतं वा? क्षणमेकम् महोदय, अस्तु। संस्कृतेन लेखनार्थं प्रयत्नं कुर्मः, किन्तु मध्ये मध्ये आङ्ग्लभाषायां किञ्चित् एक्स्प्रेशन् करणीयं वा न करणीयं? भवताम् इच्छा। यावत् शक्ति संस्कृतेन लेखितुं प्रयत्नं कुर्वन्तु, अन्यथा कस्यामपि नाम 3 भाषाः अस्माभिः स्वीकृताः। एतासु 3 भाषासु भवन्तः लेखितुं शक्नुवन्ति। अन्यस्यां भाषायां कृपया तेलुगु भाषायां लेखितुं शक्नोमि वा इति केनचित् अत्र पृष्टमस्ति। तेलुगु भाषायाम् अहं तु अवगन्तुं शक्नोमि। यदि भवद्भिः तेलुगु भाषायां लेखितुं पृष्टम्, अन्यः कश्चित् पुनः तमिळु भाषायाम्, अन्यः पुनः अन्यस्यां भाषायां लेखितुम् इच्छामि इत्युक्ते मम कष्टं भवेत्। अतः इमाः 3 भाषाः मया स्थापिताः। आङ्ग्लं वा संस्कृतं वा अथवा हिन्दी वा एतासु 3 भाषासु भवन्तः लेखितुं शक्नुवन्ति। परन्तु अस्माकम् अभीप्सितं किमित्युक्ते अत्र सम्पूर्णस्य श्लोकस्य यावत् विवरणं भवन्तः कर्तुं शक्नुवन्ति तावत् विवरणं भवन्तः कुर्युः इत्येव। तेन विषयस्य स्पष्टता भवेत्। प्रश्नानामपि अयमेव विषयः। प्रश्नाः यादृशाः भवन्ति चेदपि तदनुगुणं समाधानं, समुचितं समाधानं, स्वाभिप्रायं सम्यक् स्वाभिप्रायपूरितं समाधानं सम्यक् लिखयेयुः इत्येव तात्पर्यम्। अवगतं वा? महोदय, कथं लिखनीयं तर्हि? यदि सोमवासरे परीक्षा भविष्यति तर्हि
लाइव परीक्षा भविष्यति अथवा क्वेश्चन पेपर अपलोड करिष्यति वयं सर्वे उत्तरान् तद्विषये इतोपि चिन्तनं कर्तव्यमस्ति तद्विषये नाम अत्र वसुधा महोदय्या किञ्चित् भाषणं कृत्वा तद्विषये अन्तिमः निर्णयः कथं योजनं कर्तव्यमिति निर्णयः तत् स्वीकरणीयः अस्ति एतावता सः विषयः न निश्चितः तस्मात् पूर्वं निश्चयः इत्युक्ते एतदेव भवन्तः सर्वेपि एवं लेखने समर्थाः भवेयुः इत्येव ततः परं तत्र सा वसुधा महोदय किमपि वक्तुकामास्ति उच्यते राम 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 तद् असेस्मेंट विषये वयं अन्तिमकक्षा मध्ये एतत् सर्वं विषये डिटेल्स प्रेषयामि तस्मिन् दिने एव कदा भवति कथं भवति एतत् सर्वाणि विषये अहं सूचयामि तावदेव तस्मात् पूर्वं नाम परीक्षाणां कृते एतेषां सिद्धता अपेक्षिता खलु अतः मया किञ्चित् पूर्वम् उक्तं तदेव वयं प्रायः एकसप्ताहः भवतां सर्वेषां समयः भवति तदनन्तरम् इतोपि समयः भवितुमर्हति अद्य सोमवासरः अग्रिमः सोमवासरः वर्तते नाम सप्ताहात्मकः समयः भवतां विद्यते तदनन्तरम् इतोपि समयः भवितुमर्हति न्यूनातिन्यूनं तदेव वयं प्रायः 10 वा 15 डेज दातुं शक्यते तत्र तेषां मध्ये अन्यदपि भवति एतावन्ति दिनानि सन्ति इति कृत्वा जनानाम् आसक्तिः अपि अपगच्छति अहं यतः तस्मिन् दिने कदाचित् परीक्षा अस्ति इति कृत्वा 9 दिनानि त्यज्यन्ते दशमे दिने पठित्वा एकादशाः लिख्यते तदपि कष्टमस्ति अस्तु विचारयामः एतत् विषये अस्तु अस्तु निर्णयः प्रायः अग्रे स्वीकरिष्यते परन्तु इदानीं भवद्भिः नाम परीक्षा स्वरूपमेव भवति इति ज्ञातव्यं तदेव तात्पर्यम् अत्रापि कदाचित् परिवर्तनादिकं किमपि भवितुम् अर्हति इति मन्ये अहं सम्यक् न जानामि परन्तु एवं भवितुम् अर्हति सामान्यतया आपाततः अवगतं वा सर्वे आमां तर्हि परीक्षा केवलं लेखनीयम् अथवा मौखिक अपि भविष्यति मौखिकी परीक्षा मास्तु लेखन परीक्षा पर्याप्ता अस्तु अस्तु वयम् एकवारं पारायणं कृत्वा तदनन्तरम् अन्तिमं श्लोकं पठिष्यामः अस्तु एकेपि पारायणं कुर्वन्तु अस्तु तस्मात् पूर्वं प्रार्थना कर्तव्या अहं प्रार्थनां जानन्ति वा भवत्सु केऽपि हरि ओम् अस्तु अहं प्रार्थनां करोमि आम् अस्तु येनाक्षरसमाम्नाय मधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् येन द्योतान् गिरपुन् अहं न जानामि तत् भवतु अत्र पारायणं कुर्मः अत्र सः श्लोकः आगच्छति तत्रैव ज्ञास्यामः इदानीम् आरम्भात् सर्वैः श्लोकाः कथं पठनीयाः इति ज्ञातं वा श्लोकाः यदि ज्ञायन्ते तदनन्तरं भवन्तः कण्ठस्थीकर्तुं शक्नुवन्ति ततः भवन्तः श्लोकान् लेखितुं शक्नुवन्ति यदि कस्यापि शंका वा प्रश्नः वा अस्ति तर्हि प्रष्टुं शक्नुवन्ति केवलं पठने अस्तु एकेपि पारायणं कुर्वन्ति वा अहं करोमि महोदय आम् कुर्वन्तु अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा शास्त्रानुपूर्वं तद्विद्याद्यथोक्तं लोकवेदयोः
प्रसिद्धमपि शब्दार्थमविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम्। त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा। स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमा स्मृताः। अनुस्वारो विसर्गश्च कः पौ चापि पराश्रितौ दुःस्पृष्टश्चेति विज्ञेयो लकारः प्लुत एव च। आत्मा बुद्ध्या समेत्यार्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम्। मारुतस्तूरसि चरन् मन्द्रं जनयति स्वरं प्रातः सवनयोगन्तं छन्दो गायत्रमाश्रितम्। कंठे माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगं तारं तार्तीयसवनं शीर्षण्यं जागतानुगम्। सोदीर्णोमूर्ध्न्यभिहतो वक्त्रमापद्यमारुतः वर्णान् जनयते तेषां विभागः पञ्चधा स्मृतः। स्वरतः कालतस्थानात् प्रयत्नानुप्रदानतः इति वर्णविदः प्राहुर्निपुणं तन्निबोधत। उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः ह्रस्वो दीर्घः प्लुत इति कालतो नियमा अचि। उदात्ते निषादगान्धारावनुदात्त ऋषभधैवतौ स्वरितप्रभवाह्येते षड्जमध्यमपञ्चमाः। अष्टौ स्थानानि वर्णानामुरः कण्ठः शिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ च तालु च। ओभावश्च विवृत्तिश्च शशसारेफ एव च जिह्वामूलमुपध्मा च गतिरष्टविधोष्मणः। यद्यो भावप्रसन्धानमुकारादिपरं पदं स्वरान्तं तादृशं विद्याद्यदन्यद्व्यक्तमूष्मणः। हकारं पञ्चमैर्युक् क्षम्यताम् हकारं पञ्चमैर्युक्तं हकारं पञ्चमैर्युक्तमन्तस्थाभिश्च संयुतम् उरस्यन्तं विजानीयात् कण्ठ्यमाहुरसंयुतम्। कण्ठ्यावहाविचुयशास्तालव्या ओष्ठजावुपु स्युर्मूर्धन्या ऋटुरषा दन्त्या लितुलसा स्मृताः। जिह्वामूले तु कुः प्रोक्तो दन्त्योष्ठ्योपस्मृतो बुधैः ए ऐ तु कण्ठतालव्या ओ औ कण्ठोष्ठजौ स्मृतौ। अर्धमात्रा तु कण्ठ्यस्तैकारयोर्भवेत् ओकारौकारयोर्मात्रा तयोर्विवृतसंवृतम्। संवृतं मात्रिकं ज्ञेयं विवृतं तु द्विमात्रिकं घोषा वा संवृताः सर्वे अघोषा विवृताः स्मृताः। स्वराणामूष्मणाञ्चैव विवृतं करणं स्मृतं तेभ्योऽपि विवृता वेङ्गौ ताभ्यामैचौ तथैव च। अनुस्वारयमानाञ्च नासिकास्थानमुच्यते अयोगवाहा विज्ञेया आश्रयस्थानभागिनः। अलाबुवीणा निर्घोषो दन्तमूल्यस्वरानुगः अनुस्वारस्तु कर्तव्यो नित्यं ह्रोष्येषु च। अनुस्वारे विवृत्यान्तु विरामे चाक्षरद्वये द्विरोष्ठ्यौ तु विगृह्णीयाद् यत्रौकारवकारयोः। व्याघ्री यथा हरेत् पुत्रान् दंष्ट्राभ्यान्न च पीडयेत् भीतापतनभेदाभ्यां तद्वद्वर्णान् प्रयोजयेत्। यथा सौराष्ट्रिका नारी तक्रां इत्यभिभाषते एवं रङ्गाः प्रयोक्तव्याः खे अरां इव खेदया।
रंगवर्णं प्रयुञ्जीरन् नोग्रसेत् पूर्वमक्षरं दीर्घस्वरं प्रयुञ्जीयात् पञ्चान्नासिक्यमाचरेत् पश्चान्नासिक्यमाचरेत् पश्चान् क्षम्यतां पश्चान्नासिक्यमाचरेत् हृदये चैकमात्रस्त्वर्धमात्रस्तु मूर्धनि नासिकायां तथार्धं च रङ्गस्यैवं द्विमात्रता हृदयादुत्करे तिष्ठन् कांस्येन समनुस्वरन् मार्दवं च द्विमात्रं च जघन्वा इति निदर्शनम् मध्ये तु कम्पयेत् कम्पमुभौ पार्श्वौ समौ भवेत् सरङ्गं कम्पयेत् कम्पं रथीवेति निदर्शनम् एवं वर्णाः प्रयोक्तव्या नाव्यक्ता न च पीडिताः सम्यग् वर्णप्रयोगेण ब्रह्मलोके महीयते गीति शीघ्री शिरः कम्पी तथा लिखितपाठकः अनर्थज्ञोऽल्पकण्ठश्च षडेते पाठकाधमाः माधुर्यमक्षरव्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लयसमर्थं च षडेते पाठका गुणाः शङ्कितं भीतिमुद्घुष्टम् अव्यक्तमनुनासिकं काकस्वरं शिरसिकं तथा स्थानविवर्जितम् उपांशुदष्टं त्वरितं निरस्तं विलम्बितं गद्गदितं प्रगीतं निष्पीडितं ग्रस्तपदाक्षरं च वदेन्न नदीनं न तु सानुनास्यम् क्षणमेकम् अत्र वदेन्नदीनमित्येव अत्र टङ्कणदोषो वर्तते वदेन्नदीनं न तु सान्नास्ति भवद्भिः यथा आदौ पठितं तथैव अयं टङ्कणदोषः वदेन्नदीनं न तु सानुनास्यम् वदेन्नदीनं वा महोदय एवं वदेन्नदीनं तावदेव अस्तु प्रातः पठेन्नित्यमुरस्थितेन स्वरेण शार्दूल ऋतोपमेन मध्यन्दिने कण्ठगतेन चैव चक्राह्वसङ्कूजितसन्निभेन तारन्तु विद्यात् सवनं तृतीयं शिरोगतं तच्च सदा प्रयोज्यं मयूरहंसान्यभृतस्वराणां तुल्येन नादेन शिरस्थितेन अचोस्पृष्टायण अनुष्टुप् वा अत्र अनुष्टुपेव परन्तु अचोस्पृष्टाः यणस्त्रीषन् नियमस्पृष्टाः इति तावत्पर्यन्तम् अथवा अचोस्पृष्टाः यणस्तु इति पच्यते तर्हि तथा संहिता न भवति सन्धिः अवश्यम् अत्र भवति अचोस्पृष्टायणस्त्रीषन् नेमस्पृष्टाः शलस्पृताः शेषास्पृष्टाः हलः प्रोक्ता निमोधानुप्रदानतः न्यमोनुनासिका नह्रौ नादिनो हझषस्पृताः ईशन्नादायनो जश्वासिनस्तु खपादयः ईशश्वासांश्चरो विद्याद् गोधर्मित प्रचक्षते गोर्धामैतत् प्रचक्षते वाचः निवासस्थानं वाचः निवासस्थानं गोर्धामितत् प्रचक्षते गोर्धाम एतत् क्षम्यतां गोर्धामैतत् प्रचक्षते क्षम्यतां दाक्षीपुत्रपाणिनिना येनेदं व्यापितं भुवि छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते ज्योतिषामयनं चक्षुर्
निरुक्तं श्रोत्रमुच्यते शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं तस्मात् सांगमधीत्यैव ब्रह्मलोके महीयते उदात्तमाख्यातिवृषोऽङ्गुलीनां प्रदेशिनी मूलनिविष्टमूर्धा उपान्तमध्ये स्वरितं धृतं च कनिष्ठिकायामनुदात्तमेव उदात्तं प्रदेशिनीं विद्यात् प्रचयं मध्यतोऽङ्गुलिं निहतन्तु कनिष्ठिक्यां स्वरितोपकनिष्ठिकाम् अन्तोदात्तम् आद्युदात्तम् उदात्तमनुदात्तम् ओहो क्षम्यताम् अत्र गद्यमेव वर्तते अत्र छन्दः किमपि नास्ति केवलं किमपि नास्ति गद्यमेव परन्तु तत्र नाम मध्ये सर्वत्रापि परितः श्लोकाः सन्ति इति कृत्वा अत्रापि संख्या लिखिता तावन्मात्रमेव अत्र विशिष्य छन्दः किमपि नास्ति ओके अन्तोदात्तमाद्युदात्तमुदात्तमनुदात्तं नीचस्वरितं मध्योदात्तं स्वरितं द्व्युदात्तं त्र्युदात्तमिति नवपदशय्या अग्निः सोमः प्रभो वीर्यं हविषां स्वर्बृहस्पतिरिन्द्रा बृहस्पति अग्निरित्यन्तोदात्तं सोम इत्याद्युदात्तं प्रेत्युदात्तं व इत्यनुदात्तं वीर्यं नीचस्वरितं हविषां मध्योदात्तं स्वरिति स्वरितं बृहस्पतिरिति द्व्युदात्तमिन्द्रा बृहस्पति इति त्र्युदात्तम् अनुदात्तो हृदिज्ञेयो मूर्धन्युदात्त उदाहृतः स्वरितः कर्णमूलीयः सर्वास्ये प्रचयस्मृतः चाशस्तु वदते मात्रां द्विमात्रं चैव वायसः शिखीरौति त्रिमात्रं तु नकुलस्त्वर्धमात्रकम् कुतीर्थादागतं दग्धमपवर्णं च भक्षितं न तस्य पाठे मोक्षोऽस्ति पापाहेरिव किल्बिषात् सुतीर्थादागतं व्यक्तं स्वाम्नाय्यं सुव्यवस्थितं सुवक्त्रेण प्रयुक्तं ब्रह्मराजते मंत्रो हीनस्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्रशत्रुस्वरतोपराधात् अनक्षरं हतायुष्यं विस्वरं व्याधिपीडितम् अक्षताशस्त्ररूपेण वज्रं पतति मस्तके हस्तहीनं तु योधीते स्वरवर्णविवर्जितं ऋग्यजुस्सामभिर्दग्धो वियोनिमधिगच्छति हस्तेन वेदं योधीते स्वरवर्णार्थसंयुतं ऋग्यजुस्सामाभिः पूतो ब्रह्मलोके महीयते ऋग्यजुस्सामभिः पूतो ब्रह्मलोके महीयते क्षम्यताम् शङ्करः शङ्करीं प्रादाद्दाक्षीपुत्राय धीमते वाङ्मयेभ्यः समाहृत्यं देवीं वाचमिति स्थितिः वाग्मयेभ्यः समाहृत्य वाङ्मयेभ्यः समाहृत्य देवीं वाचमिति स्थितिः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः
येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। एवं धन्यवादः। एतावत्पर्यन्तम् अस्माभिः दृष्टम्। अयं श्लोकः द्रष्टव्यः। इदानीं भवतां सन्देहादिकम् अस्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति, नो चेत् इमं श्लोकमपि पठिष्यामि। अस्तु, इमं श्लोकं पठित्वा तदनन्तरम् अन्यः विषयः अस्ति तन् पश्यामः। अत्र अस्मिन् श्लोके पाठभेदः वर्तते। त्रिनयनमुखनिःसृतामिमाम् इति प्रथमा पङ्क्तिः क्वचित् पुस्तकेषु वर्तते, बहुषु पुस्तकेषु वर्तते। त्रिनयनम् अभिमुखनिःसृताम् इत्यपि क्वचित् पुस्तकेषु वर्तते। त्रिनयनम् अभि नाम अभि इति किञ्चित् कर्मप्रवचनीयसंज्ञकं नाम पदम्। एतद्योगे त्रिनयन इत्यस्मात् द्वितीया विभक्तिः भवति। त्रिनयनं नाम त्रिनयनं परितः इत्यर्थः। तत्र अभिरभागे भाग भिन्ने अर्थे लक्षणादौ लक्षण इत्थम्भूताख्याने अत्र द्वितीया भवति इत्युच्यते। त्रिनयनम् अभि इत्यत्र नाम मुखनिःसृतामिमां नाम त्रिनेत्रस्य शिवस्य मुखान्निःसृतामिमाम् इत्येव अर्थः। अयं कश्चन पाठः, अयम् अपपाठः इत्युच्यते। अन्यः पाठः वर्तते त्रिनयनमुखनिःसृतामिमाम्। अत्र अभि इति पदं नास्ति, त्रिनयनमुखनिःसृतामिमां तावदेव। नाम शिवस्य मुखात् आगताम् इमां शिक्षां यः पठेत् प्रयतश्च सदा द्विजः। यः द्विजः सर्वदा श्रद्धापूर्णः सन् यः इमां शिक्षां पठेत् सः धनधान्य पशुपुत्र कीर्तिमान्। धनधान्य पशुपुत्र कीर्तिभिः एवं अतुलेन सुखेन च दिवि स्वर्गे तिष्ठति। नाम सः धनधान्य पशुपुत्र कीर्तिमान् भवति, अतुलं सुखं च अश्नुते। दिवि दिवि अतुलं सुखम् अश्नुते। दिवि इत्येव नास्ति, अत्रापि अस्मिन्नपि लोके अतुलं सुखम् अश्नुते, दिव्यपि अतुलं सुखम् अश्नुते। अत्र धनधान्य पशुपुत्र कीर्तिमान् अत्र भवति, नाम यः लोके भवति। परे लोके स्वर्गे दिवि अतुलं सुखमपि प्राप्नोति। कः प्राप्नोति इत्युक्ते यः त्रिनयनमुखात् निःसृताम् इमां शिक्षां सदा श्रद्धापूर्णः आचारयुक्तः सन् श्रद्धया यः पठति सः इह लोके धनधान्य पशुपुत्र कीर्तिभिः युक्तो भवति, स्वर्गे लोकेपि अतुलं सुखं प्राप्नोति इति स्थिरम् इति उच्यते। अवगतं वा? अत्र पाठ नाम प्रथमे अभि इति पदं किञ्चित् अधिकतया वर्तते क्वचित् पुस्तकेषु नास्ति। किमर्थमेवम् अस्ति इत्युक्ते अत्र एका नाम वृत्तिः अस्ति, नाम वैताली वृत्तिः इति। तत्र लक्षणे भेदः अस्ति इत्युच्यते। क्वचित् पुस्तकेषु वैताली नाम वृत्तेः लक्षणं तावत् नाम प्रथमे एवं तृतीये च 14 मात्राः भवेयुः इति वर्तते। अन्येषु क्वचित् 16 भवेयुः इति वर्तते। अतः तद्भेदमाधारीकृत्य अत्रापि भेदः अस्ति इत्युच्यते। परन्तु नाम साधुः पाठः त्रिनयनमुखनिःसृतामिमाम् इत्येव अङ्गीक्रियते। अतः तदेव भवन्तः नाम पठन्तु। इदानीं भवतां सन्देहादिकं प्रष्टुं शक्नुमः। अपूर्वमहोदय। अन्यत्र अपि पाठभेदः दृश्यते। यथा समाम्नातम् इत्यत्रापि 49 श्लोके तथा च 53 श्लोके 53 अनक्षरमनायुष्यम् क्वचित् पुस्तकेषु अवक्षरम् इत्यस्ति, एवं खलु? अनक्षरमनायुष्यं हतायुष्यं न।
एवम् एवम् अनक्षरम् अनायुष्यम् इत्यपि एवं सः अपि अनक्षरं पाठभेदः एवम् अन्यः पाठभेदोऽपि अस्ति अत्र कुत्र इत्युक्ते अत्र 39 सात् आगतं व्यक्तम् इत्यत्र स्वाम्नातम् इत्यपि अस्ति क्वचित् पुस्तकेषु स्वाम्नाय्यम् इत्यस्ति नाम तात्पर्यभेदः नास्ति 39 परन्तु पदेषु 39 श्लोके अपि महोदय यमोनुनासिका न अमोनुनासिका अमः सत्यं तत्तु तत्र पाठनवेला एव मया उक्तमासीत् अयं विषयः अत्र अयं पाठभेदः अस्ति एवं बहुधा पाठभेदाः सन्ति शिक्षायाम् अत्र व्याख्यानान्यपि सन्ति अस्तु वयम् अन्तिममपि नाम तदपि पङ्क्तिमपि पूरयित्वा अग्रे पश्यामः अन्तिमा एका पङ्क्तिः अस्ति अत्र अथ शिक्षाम् आत्मोदात्तश्च हकारं स्वराणां यथा गीति अचोस्पृष्टोदात्तं चाशस्तु शङ्कर एकादश इत्यस्ति वस्तुतः अत्र किमपि छन्दः नास्ति अत्र किम् इत्युक्ते अथ शिक्षाम् इति आद्यः श्लोकः तस्मात् अथ इति स्वीकृतम् आत्मा बुद्ध्या समेत्यार्थम् इति षष्ठो श्लोकः तस्मात् आत्मा इति स्वीकृतं तदनन्तरम् एकादशः श्लोकः उदात्तश्च अनुदात्तश्च इति तदनन्तरं षोडशः श्लोकः हकारं पञ्चमे युक्तम् एवञ्च पञ्च श्लोकान् स्वीकृत्य पञ्चानां श्लोकानाम् आद्यं पदम् अत्र गृहीतं वर्तते एवं कथनेन नाम अस्याः शिक्षायाः अध्ययनं एकादशसु दिनेषु सम्पद्यते इति सूच्यते नाम पञ्च श्लोकाः एकस्मिन् अहनि पठ्यन्ते एवञ्च एकादशसु दिनेषु अस्याः शिक्षायाः समाप्तिः भवेत् इति वस्तुतः पाणिनीयव्याकरणसूत्राणामपि एतादृशः नियमः वर्तते शिक्षायामपि अयं नियमः आश्रितः एवञ्च अस्माभिः प्रायः 11 दिनानि न प्रायः 13 दिनानि स्वीकृतानि 13 इत्युक्ते आरम्भकक्षायां तावत् सम्पूर्णतया उपोद्घातः उक्तः आसीत् उपोद्घातस्य अपेक्षा अस्ति इति मया चिन्तितम् उपोद्घातः वक्तव्यः इति तदनन्तरं क्वचित् विवरणार्थं समयः स्वीकृतः आसीत् अतः अस्माभिः 11 दिनेषु इयं शिक्षा न समापिता भवतु अत्र राजाज्ञा किमपि नास्ति अत्र न समाप्यते चेदपि अत्र धर्मशास्त्रेषु कुत्रापि प्रायश्चित्तादिकं किमपि न विधीयते अतः चिन्ता मास्तु परन्तु एवं सम्प्रदायः अस्ति इत्येव मया उच्यते इदानीं भवतां प्रश्नाः सन्ति तर्हि प्रष्टुं शक्नुवन्ति नो चेत् अत्र अन्ये केचित् विषयाः वक्तव्याः सन्ति तानपि अहं वदामि अपूर्व महोदय भवद्भिः हेण्ड् रेस् कृतम् अथवा एके महोदय परीक्षार्थं श्लोकानि कण्ठस्थीकरणीयानि वा एवं लेखनीयानि आद्यं पदं दीयते अन्तिममपि पदं दीयते मध्ये भवद्भिः पूरणीयं तदेव आदौ उक्तं भवतु अस्तु तद्विषये बुधवासरे स्पष्टतया वदिष्यामः यतः अन्तिमः निर्णयः न स्वीकृतः नाम एवं भवितुमर्हति इति मया निदर्शनत्वेन तथा उक्तं 99% तथा भवति कदाचित् अत्र भेदः अपि स्यात् नाम बुधवासरे वयं वाट्सप् द्वारा वा अथवा कक्षायां वा तद्विषये स्पष्टं करिष्यामः अस्तु धन्यवादः अन्ततो गतौ भवद्भिः श्लोकास्तु पठनीयाः परीक्षा कयाचिद्वा रीत्या भवतु नाम भवद्भिः श्लोकाः पठ्यन्ते चेदेव प्रयोजनं नो चेत् किमपि प्रयोजनं न भवति अत्र श्लोकाः पठ्यन्ते चेदेव विषयः बुद्धौ तिष्ठति अन्यथा विषयः बुद्धौ न तिष्ठति अस्तु अन्य प्रश्नः आचार्य अनुस्वारे विवृत्यान्तु विरामे चाक्षरद्वये 24 विरोष्ठौ विगृह्णीयात् यत्र ओकारवकारयोः नाम यत्र औकारवकारयोः वा यत्र औकारवकारयोः न यत्र ओकार इत्येव तत्र सन्धौ यत्र औकारवकारयोः इति वर्तते अथवा क्षणमेकम् अहम् इदानीमेव वदामि क्षणम् तस्य श्लोकस्य संख्या का एकवारं वक्तुं शक्नुवन्ति वा 24
अत्र क्षणं ओकार वकारयोः ओकार वकारयोः इत्येव ओकार वकारयोः उच्चारणकाले यथा ओष्ठयोः किञ्चित् दिः अधः पातः भवति एवं अनुस्वार उच्चारणे विवृत्ति उच्चारणे विरामसमये च ओष्ठ्योः किञ्चित् विकृतिः भवेत् इति। अस्तु अस्तु स्पष्टं धन्यवादः। अस्तु अन्य प्रश्नाः? महोदय नमस्ते। उच्चारणविषये एकः प्रश्नः अस्ति। गिरः पुंसाम् इति अस्ति वा गिरः पुंसाम् इति अस्ति? गिरः पुंसाम् फ आगच्छति वा? नैव आगच्छति। फा इति उच्चारणं संस्कृते नास्ति एव। फा इति उच्चारणसमये इतः पूर्वमपि प्रायः उक्तमेव नाम दन्ताग्राणां पा इति अत्र वायोः त्यागपूर्वकं ओष्ठस्य स्पर्शः भवति। तादृशस्पर्श नाम विवरणं कुत्रापि संस्कृतशिक्षासु मया न दृष्टं। पा इति उच्चारणं कुत्रापि नास्ति। सो गिरः पुंसाम् इति एव भवति किल? एवं गिरः पुंसाम् इत्येव गिरः पुंसां तथैव भवति। अहं मया फ श्रूयते अतः एव अहं पृच्छामि। गिरः पुंसाम् इति अस्ति, गिरः पुंसाम् इति अपि अस्ति, परन्तु मया गिरः पुंसाम् इत्येव न अवगतं महोदय। न भवती एकवारं यथा उच्चार्यते एकवारं तथा उच्चारयतु, तदा वयं श्रोतुं शक्नुमः। गिरः पुंसाम् एकम् अस्ति। If you are actually saying the visarga गिरः पुंसाम्, नो चेत् गिरः पुंसाम् इति भवति किल? उपत्मानीयम् अस्ति चेत् गिरः पुंसाम् इति भवति। तत्र पकार एव वदति भवती अपि। तत्र पा इति उच्चारणं मया अवगन्तुं न शक्यते। भवती पा इत्येव स्पष्टं वदति। भवान् यदा वदति तदा मया फ श्रूयते। गिरः पुंसाम् इत्यत्र पा श्रूयते वा? भवान् विसर्गस्य उच्चारणं करोति वा? गिरः अर्थविसर्ग उच्चारणं। गिरः पुंसाम् इत्युक्तौ सम्पूर्णविसर्गः, गिरः पुंसाम् इत्युक्तौ अर्धविसर्गः, विसर्गस्य अर्धभागः। ओ अर्धम् अस्ति, अतः फ इति श्रूयते। इदानीम् अवगतम्। तत्र विसर्गस्य अर्धभागः श्रूयते, फु इति न श्रूयते। इदानीम् एकं वदामः किं फकारादिपदं किमपि न स्मर्यते। फा इति फलम् इति केचित् वदन्ति, कथञ्चित् असाध्येव फलम् इति वदन्ति। फलम् इत्यत्र अर्धविसर्गः अपि नास्ति सः। इदानीं गिरः पुंसाम् इत्यत्र अर्धविसर्गः अस्ति, फलम् इत्यत्र अर्धविसर्गः अस्ति वा? फलम् इत्यत्र अयं कश्चन वर्णः यः संस्कृते नास्ति। सो गिरः फलं तदेव भवति किल? एवम्। अस्तु, धन्यवादः महोदय। अस्तु, इदानीं भवतां प्रश्नाः सन्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति। आरम्भः अन्येपि। अत्र सर्वप्रथमं भवद्भिः अत्र विशिष्य वर्णानाम् आभ्यन्तरप्रयत्न बाह्यप्रयत्न ज्ञानं ज्ञातव्यं। भवद्भिः सर्वैः ज्ञातं वा न वा? केषां वर्णानां के प्रयत्नाः अपेक्षिताः भवन्ति, के आभ्यन्तरप्रयत्नाः, के बाह्यप्रयत्नाः, केषां वर्णानाम् इमे प्रयत्नाः भवन्ति? प्रायः अत्र शिक्षा श्लोक अध्ययनकाले एव अस्माभिः दृष्टं, परन्तु विशिष्य भवद्भिः ज्ञातव्यम्। आभ्यन्तरयत्नाः के, बाह्ययत्नाः के इत्यपि ज्ञातव्यं। तौ कीदृशौ कदा तयोः नाम तयोः स्थितिः भवति इत्यादिकमपि ज्ञातव्यम्।
पुनः आचार्य? एकवारं वदतु महोदय। अन्ये केपि किमपि पृच्छन्ति वदतु। चतुर्विंशति श्लोके पीपीटी मध्ये औकार वकारयोः अस्ति खलु? एवम् अत्र यत्र औकारवकारयोः इत्यस्ति, परन्तु अयं टङ्कणदोषः अनवधारणात् कृतः वर्तते। अहम् एतत् पुनः परिष्कृत्य दास्यामि। एतत् अन्यत् पीपीटी आरम्भे शिक्षा परिचयार्थं यत् पीपीटी निर्मितमस्ति तदपि अहं प्रेषयामि। तदपि भवतां परीक्षायै उपयुज्यते इत्येव अहं चिन्तयामि। तत् केवलम् एतत् इदानीं भवतां नाम कश्चन ब्लू प्रिंट भवतु इत्येव धिया मया तन्निर्मितमस्ति। वस्तुतः अस्माभिः शिक्षा पाणिनीयशिक्षा दृष्टा। एतावता शिक्षाशास्त्रं भारतीयं ध्वनिशास्त्रं ज्ञातमिति सम्पूर्णतया वक्तुं नैव शक्नुमः। इतोपि बहवः विषयाः सन्ति, वाक्यपदीये बहवः विचाराः सन्ति, अन्यासु शिक्षासु अपि बहवः विचाराः सन्ति। इतोपि विशिष्य अत्र वर्णसङ्ख्याविषये एव महान् विचारः वर्तते। 64 वर्णाः इति वर्तन्ते। 64 इत्येव एते एव किमर्थम् इति पुनः तत्र महान् विचारः वर्तते। तत्र बहवः मतभेदाः सन्ति। नाम लकारस्य नाम अस्माभिः पृथक् वर्णत्वेन स्वीकारः कृतः, परन्तु सर्वे तत् न मन्यन्ते। केचित् तत्र किम् अनुस्वारमेव अनुस्वारं दीर्घम् अनुस्वारं केचित् मन्यन्ते। नाम दीर्घम् अनुस्वारं नाम द्विमात्रिकम् अनुस्वारं केचित् मन्यन्ते। रङ्गविषये यथा उक्तं तद्वत् रङ्गस्यैव वर्णत्वं केचित् मन्यन्ते। एवमेव केचित् डा ढा इत्यनयोः दुष्पृष्टत्वम् अङ्गीकृत्य तयोः वर्णत्वम् अस्ति इति केचित् मन्यन्ते। पुनः ते इतरे तन्न मन्यन्ते। एवम् अत्र इतोपि बहवः गभीराः विचाराः सन्ति। अस्माभिः अन्ततो गत्वा वस्तुतः नैव दृष्टं, केवलं शिक्षाशास्त्रस्पर्शः कृतः तावदेव। इतोपि भवन्तः अत्र गभीरम् अध्ययनं कर्तुं शक्नुवन्ति, कुर्वन्ति इत्येव अहमपि आशासे। यतः पाश्चात्यं ध्वनिशास्त्रं तावत् बृहत् वर्तते, विस्तृतमपि वर्तते। एवमेव भारतीयं ध्वनिशास्त्रमपि इतोपि विस्तृततमम् आसीत्, इदानीमपि वर्तते। पाश्चात्यध्वनिशास्त्रं वस्तुतः अस्मादेव गतं, तत् वयं स्थिरं दृढं वक्तुं शक्नुमः। लैंग्वेज पुस्तकादारभ्य ये ध्वनिशास्त्रनिपुणाः पाश्चात्याः सन्ति ते सर्वेपि अस्मादेव सिद्धान्तान् स्वीकृत्य उक्तवन्तः। तत्र वस्तुतः अस्माकं अयं सम्बद्धः विषयः नास्ति, परन्तु तैः भारतीयविज्ञानात् विज्ञानस्य ज्ञानात् पूर्वं बहवः विचित्राः क्रियाः कृताः। वर्णोच्चारणविषये किं ते कुर्वन्ति इत्यादिकं भौतिकत्वेन ज्ञातुं नासिकाच्छेदनादिकं जिह्वाच्छेदनादिकमपि बहुभिः कृतं। तत्र एक्स्रे इत्यादिकं सर्वं संस्थाप्य कथम् उच्चारणं वयं कुर्मः, तत्र उच्चारणकाले अन्तः किं भवति इत्यादिकं सर्वं तैः दृष्टं। तत्तु तैः बौद्धिकतया ज्ञातुं कृतं वर्तते, परन्तु अस्माकं काले एवं विधं किमपि नास्ति। आरम्भात् नाम योगज्ञानेन एव एतत् सर्वं सम्पाद्यम्। एकम् अन्यदपि आयुर्वेदेषु उच्यते विशिष्य, नाम मृतशरीरस्य राज्ञाम् अनुमत्य श्मशानेषु गत्वा नाम तेषां परीक्षादिकं कर्तुं शक्यते इति मया क्वचित् आयुर्वेदपुस्तके एव पठितं, तदपि दृष्टं। परन्तु न तावता वर्णोच्चारणज्ञानं सम्भवति। वर्णोच्चारणज्ञानं भवेत् इत्युक्ते केवलं योगज्ञानमेव। इदानीम् अत्र एतावन्तः विचाराः, एतावन्तः मतभेदाः सन्ति। न कोऽपि ऋषिः तत् आधुनिकयन्त्रेण दृष्टवान्। कथं ज्ञातम् इत्युक्ते केवलं नाम आत्मचक्षुषा एव तैः सर्वैः ज्ञातं, योगचक्षुषा एव, योगेनैव ज्ञातं।
अतः एकैकः नाम ऋषिः स्वकीयेन अभिप्रायेण एकैकं किञ्चित् विधानम् अनुसृत्य एवं वदन्तः सन्ति। परन्तु अतः एकैकस्य ऋषेः अयमयम् अभिप्रायः इति कृत्वा बहवः भिन्नाः अभिप्रायः इति न चिन्तनीयं। तत्र वर्णोच्चारणरीतेः वस्तुतः तत्र सामाजिकपरिस्थितेः कारणं, वातावरणपरिस्थितिः कारणं। वातावरण परिस्थितौ अस्माकं शरीरस्य सौकर्यानुगुणम् उच्चारणं सम्भवति। अतः देशे एवं विधं बहुविधम् उच्चारणं किञ्चित् भिन्नं किञ्चित् भिद्यते। अतः एतदेव उच्चारणं साधु एतद् उच्चारणम् असाधु इति वयं बलात् वक्तुं न शक्नुमः। परन्तु वेदे तावत् वेदेपि एवमेव वर्तते। वेदेपि यथा शाखं भेदाः भवन्ति। नाम एकस्यां शाखायां वेदोच्चारणं यथा अस्ति तद्वदेव सर्वासु शाखासु भवेत् इति नियमः नास्ति। परन्तु सामान्याः विषयाः समानाः भवन्ति। सामान्येषु विषयेषु भेदः न भवति, परन्तु प्रतिशाखं विशेषाः भवन्ति। ते विशेषाः किमर्थं भवन्ति इत्युक्ते तत्र मन्त्राणाम् अक्षराणां मध्ये सन्निवेशवशात् नाम द्वयोः अक्षरयोः वर्णयोर्वा समवस्थानं यदा भवति तदा वातावरणदृष्ट्या सर्वदापि एका एव रीतिः भवेत् इति नास्ति। तत्र भिन्ना रीतिः भवति। एतत् भवन्तः आङ्ग्लभाषया सम्यक् ज्ञातुं शक्नुवन्ति। अस्माकं मातृभाषास्वपि एवम् अनुभवः भवत्येव, परन्तु विशिष्य आङ्ग्लभाषया सम्यक् ज्ञातुं शक्नुवन्ति। अत्र भारतीयाः आङ्ग्लम् एकया रीत्या वदन्ति, अमेरिका देशे अन्यया रीत्या वदन्ति, ब्रिटन् देशे अन्यया रीत्या वदन्ति, चीन देशे अन्यया रीत्या वदन्ति, आस्ट्रेलिया मध्ये अन्यया वदन्ति। तत्र एका रीतिः नास्ति। किमर्थं नास्ति इत्युक्ते तत्र वातावरणस्थितिः कारणं मातृभाषा प्रभावः कारणम्। एवमेव अत्रापि आधुनिककालसम्पर्कवशात् अपि नाम एवं विधाः भेदाः भावः भवन्ति, भवितुमर्हन्ति। अस्तु, अतः अन्ततो गत्वा एतदेव पाणिनीयशिक्षा सम्पन्ना इति कृत्वा भवद्भिः शिक्षाशास्त्राध्ययनं समापितं सम्पन्नमिति न समापनीयं। यथाशक्ति यथासम्भवम् इतराः शिक्षाः अपि पठितुं प्रयत्नं कुर्वन्तु। वस्तुतः इयं भूमिका मात्रं वर्तते। भवन्तः यां कामपि शिक्षां पठन्ति तर्हि अत्रत्याः एव विषयाः भवन्ति, परन्तु भिन्नैः लिखिताः भवन्ति। इतोपि विचाराः क्वचित् अधिकाः भवन्ति, क्वचित् न्यूनाः भवन्ति। विषयस्तु अयमेव सर्वत्रापि भवति। नाम अत्रापि नाम अन्तिमे एवमेव उक्तं, वाङ्मयेभ्यः समाहृत्य इमां देवीं वाचं पाणिनये प्रादत् इति श्लोकः अस्माभिः अधीतः। नाम शिक्षावाङ्मये वर्णोच्चारणविधाने यावन्ति मतानि सन्ति तेषां सर्वेषां मतानां प्रस्तावः अत्र विद्यते। क्वचित् सिद्धान्तः अपि अयमेव भवति, परन्तु क्वचित् यथा शिक्षं यथा वेदशाखं तत्तद् भिद्यते। भवन्तः नाम यां काञ्चन शिक्षां स्वीकुर्वन्तु, स्वकीयेन प्रयत्नेन यत्किञ्चित् पठितुं प्रयत्नं कुर्वन्तु। यावद् अवगम्यते तावद् अवगम्यते, यत्र नावगम्यते तत्र व्याख्यां पश्यन्तु अथवा अन्यां शिक्षां पश्यन्तु। कदाचित् एकया एव शिक्षया वयं सर्वविधं ज्ञानं प्राप्तुं नैव शक्नुमः। अन्यां शिक्षां पठन्तु, तत्र एतत् सम्बद्धं किमपि ज्ञायते। अतः मम अत्र शिक्षापाठनस्य अन्तिमं लक्ष्यं तदेव, आद्यमपि लक्ष्यं तदेव, अन्तिमपि लक्ष्यं तदेव। भवन्तः यावन्तः अत्र श्रद्धालवः वा उत्सुकाः वा इच्छवः वा सन्ति ते सर्वेपि शिक्षावाङ्मये इतोपि नितान्तं श्रद्धया पठन्तु इत्येव। अतः अस्माकं ध्वनिशास्त्रात् पाश्चात्यध्वनिशास्त्रादेव ज्ञातव्यम् इति कुत्रापि नास्ति। अस्तु महोदय, अस्माकं परीक्षायाः प्रश्नाः कीदृशाः इति भवान् वदतु कृपया। तावदेव पाणिनीयशिक्षायाः परिचयं कुरुतः इति नाम प्रथमं शिक्षावाङ्मयस्य इतिहासं लिखतः इति कश्चन प्रश्नः भवति इति चिन्तयन्ति। शिक्षाशास्त्रस्य इतिहासं नाम मल्टिपल् चाय्स् किमपि न भवति। एकस्य अङ्कस्य प्रश्नाः 10 भवन्ति। नाम कति वर्णाः सन्ति
इति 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 प्रश्ने संशयः भवति। त्रिषष्टिः वा चतुष्षष्टिः वा लेखनीयम् इति संशयः भवति। अतः तादृशसंशयजनकप्रश्नः एकस्य अङ्कस्य कृते नैव भवति, पञ्चानाम् अङ्कानां कृते भवितुमर्हति। भवद्भिः पञ्चानाम् अङ्कानां कृते लेखनीयम्। इदानीम् एकस्य अङ्कस्य प्रश्नः किं भवति, कवर्गस्य स्थानं किम् इति भवति। कवर्गस्य स्थानं किम् इत्युक्ते भवद्भिः किं लेखनीयं, जिह्वामूले तु कुः प्रोक्तः, पाणिनीयशिक्षानुसारेण कवर्गस्य उच्चारणस्थानं जिह्वामूलम् इति लेखनीयं। किं स्थानं कवर्गस्य इति प्रश्नः, समाधानं भवद्भिः जिह्वामूलम् इति लेखनीयं। तस्य एकः अङ्कः। एवम् एकस्य अङ्कस्य 10 प्रश्नाः भवन्ति। तत्र यत्र संशयः भवतां न स्यात् तादृशप्रश्नाः एव भवन्ति, मल्टिपल् चाय्स् किमपि न भवति। पञ्चानाम् अङ्कानां तु विषय विस्तारः भवितुमर्हति। इदानीं चतुष्षष्टिः वर्णाः इति उपपादयेत इति किञ्चित् दत्तं, तदा आद्यः श्लोकः लेखनीयः। तत्र त्रिषष्टिः चतुष्षष्टिः इति विचारेण त्रिषष्टिः कथम् अथवा चतुष्षष्टिः कथम् इति नाम लेखनपूर्वकं भवद्भिः निरूपणीयम्। अन्यः प्रश्नः, अहम् ओपन् क्वश्चन् इदानीं वदामि। कथम् इत्युक्ते वर्णाः इदानीं ध्वनिशास्त्रस्य वर्णनावसरे किमर्थं वर्णानामेव आद्यत्वेन विवरणं कृतं, पदानां वा वाक्यानां वा किमर्थं विवरणं न कृतं? पदान्येव एतत् पदम् एवम् उच्चारणीयम्, एतत् पदम् एवम् उच्चारणीयम् इति वक्तुं शक्यते खलु। किमर्थं वर्णविभागः, वर्णकथनं, वर्णानाम् उत्पत्तिस्थानादिकथनम् इत्येतत् सर्वं किमर्थं, वाक्यं वा पदं वा वक्तुं शक्यते खलु इति एकः प्रश्नः भवति। तस्य समाधानं लेखनीयं। तत् समाधानं शिक्षायाम् आगतम्, अस्माभिरपि दृष्टम्। अवगतं वा? भवद्भिः यथा अवगम्यते तथा लिखन्तु, पर्याप्तम्। महोदय, परीक्षा कदा भविष्यति? तद् अग्रिमे बुधवासरे निश्चयः करिष्यते तद् विषये। बुधवासरे कदा भवति इति निश्चयं कृत्वा वदिष्यामि। प्रायः 10 दिनानि समयः। कवर्गस्थाने कण्ठः अस्ति खलु? तदेव कवर्गस्य स्थानं कण्ठः अस्ति। कौमुद्यां तथैव उच्यते, कौमुद्यां तथैव उच्यते, परन्तु अत्र तावत् जिह्वामूले तु कुः प्रोक्तः इति जिह्वामूलं कवर्गस्य स्थानम् इत्युक्तं। जिह्वामूलकण्ठः इत्यनयोः भेदः कोऽपि नास्ति। जिह्वायाः मूलं यत् तदेव कण्ठः, नाम मध्ये स्थानकृतः भेदः। जिह्वायाः मूलं कण्ठः इत्यनयोः भेदः कः इत्युक्ते, जिह्वा इयं विषय अहं दर्शयितुं न शक्नोमि। जिह्वायाः मूलं नाम आद्यं विद्यमानं सः, इदानीं कण्ठः इत्युक्तमपि स एव, मध्ये स्थानकृतः भेदः तावदेव। अतः अत्र तावत् जिह्वामूलम् इत्युक्तं पाणिनीयशिक्षामाश्रित्य। प्रश्नास्तु इमां शिक्षामाश्रित्य एव भवन्ति। अतः भवन्तः अन्यत्र ग्रन्थेषु एवमुक्तम् इति कृत्वा अत्रापि तथैव इति न लेखनीयम्। अत्र शिक्षायां यथा विवरणं तथैव लेखनीयम्। महोदय, शिक्षाशास्त्रे भाष्यग्रन्थोऽपि अस्ति वा? यथा व्याकरणशास्त्रे महाभाष्यम् इति अस्ति। पाणिनीयशिक्षायाः भाष्यम् अस्ति इति मया श्रुतं, परन्तु मयापि तन्न प्राप्तं। पाणिनीयशिक्षायाः भाष्यम् इति तु नाम मया श्रुतं, नाम एकस्मिन् पुस्तके एव तत् दृष्टं, परन्तु मयापि तत् न प्राप्तं। पाणिनीयशिक्षायाः एव प्रायः 5 टीकाः लभ्यन्ते इति उच्यते। मम सकाशे प्रायः चतस्रः टीकाः सन्ति। इतराः टीकाः कुत्र भवन्ति इत्यादिकं सर्वम् अन्वेषणीयं वर्तते। परन्तु टीकानां नामानि तु ज्ञायन्ते। सर्वाः टीकाः मम सकाशे न सन्ति। वस्तुतः वयं सर्वासां टीकानां सङ्ग्रहणमपि कर्तुं न शक्नुमः, अतः वयं न जानीमः। इदानीम् अष्टाध्यायी वर्तते, अष्टाध्याय्याः व्याख्यानम् इत्युक्ते बहूनि व्याख्यानानि भवन्ति। वयम् एकमेव इति कथं वक्तुं शक्नुमः? अष्टाध्याय्याः भाष्यं व्याकरणं, भाष्यं व्याख्यानं, काशिकाव्याख्यानं, कौमुदीव्याख्यानम्, एवम् अष्टाध्यायी भाष्यमपरं व्याख्यानम्, अष्टाध्यायी प्रवचनमिति अन्यदपि वर्तते, तदेकम्। एवम् अष्टाध्यायीम् आश्रित्य इतरे ये ग्रन्थाः आगताः ते सर्वेपि व्याख्यानात्मकाः एव। अतः वयं वक्तुं न शक्नुमः, प्रायः भवन्ति। महोदय, तर्हि कति शिक्षाशाखाः सन्ति? तन्मध्ये तेषु मध्ये भेदः, प्रधानः भेदः काः यदि वदन्ति चेत्?
प्रधानाः भेदाः इत्युक्तौ सामान्याः सिद्धान्ताः इमे एव। अत्र ये विषयाः प्रतिपादिताः ते एव। इतरे वेद उच्चारणार्थं वेदमन्त्रेषु भेदाः भवन्ति। भवन्तः अन्यां कामपि शिक्षां पठनं कुर्वन्तु, तदा किञ्चित् भवन्तः अवगन्तुं शक्नुवन्ति। मया तावान् भेदः न दृष्टः। इदानीं मया प्रायः बह्व्यः शिक्षाः मया दृष्टाः, परन्तु विशिष्य पाणिनीयशिक्षाः पठिता, बहुवारं पठिता। इतराः शिक्षाः तावद्वारं न पठिता। इदानीं भवन्तः जानन्ति शिक्षासङ्ग्रहः इति कश्चन ग्रन्थः वर्तते। शिक्षासङ्ग्रहः तस्मिन् सङ्ग्रहे प्रायः 40 शिक्षाः सङ्गृहीताः। तत्र असङ्गृहीताः अपि काश्चित् शिक्षाः सन्ति। एवमेव शिक्षायाः प्रातिशाख्यानि सन्ति। प्रातिशाख्यानि तु सन्ति एव। एवम् आगमानां विषये वयं वक्तुं न शक्नुमः। बहवः आगमाः सन्ति। शैवागमाः, वैष्णवागमाः, शाक्तेय आगमाः। तत्र सर्वस्मिन् आगमे, प्रत्येकस्मिन् आगमे शिक्षाविषयाः सन्ति। परन्तु अस्माभिः बहुधा द्रष्टव्यम्। आगमः इत्युक्तौ महान् ग्रन्थः भवति आगमः। तत्र कुत्र अयं विषयः प्रतिपादितः इति ज्ञातुं तदर्थम् आगमशास्त्रे यत्नः कर्तव्यः। ततः आगमशास्त्रं नाम मन्दिरनिर्माणार्थम् उपयुज्यते, मन्दिरे उपचारादिकं कथं क्रियते इत्यादिकं तत्र विवरणं भवति इति चिन्त्यते। तदेव नास्ति। सर्वशास्त्रसमाहारः आगमशास्त्रः इत्युच्यते। तत्र शिक्षाशास्त्रस्यापि प्रवेशः वर्तते। एवं तन्त्रशास्त्रे वर्तते, मन्त्रशास्त्रे वर्तते, सङ्गीतशास्त्रे आद्यकक्षायां मया सर्वम् उक्तं। सङ्गीतशास्त्रेपि वर्तते सङ्गीतरत्नाकरः। एवं नाट्यशास्त्रे वर्तते। नाट्यशास्त्रं भवन्तः पश्यन्तु, तत्रापि वर्णविचाराः सन्ति, भाषाभेदाः सन्ति, माण्डलिकभेदाः सन्ति। भाषायां कथं माण्डलिकभेदाः भवन्ति इत्यादिकं सम्यक् विवरणं नाट्यशास्त्रे उपलभ्यते। नाट्यशास्त्रे कथम् एतद् आगतम् इत्युक्ते तथैव आगतं चेत् नाम प्रसङ्गवशात् नाम नाट्ये नटाः कथं भवन्ति, तेषां भाषणादिकं कथं भवति इति प्रतिपादनावसरे एतत् सर्वम् आगतं स्यात्। अतः शिक्षावाङ्मयम् अस्माकम् अत्यन्तं विस्तृतमस्ति। वेदेषु तु वर्तते एव, सर्वमपि वेदादेव आगतं। तत्तु अस्माकं सिद्धः विषयः। सर्वं वेदादेव आगतम्। मौलिकाः भेदास्तु न भवन्ति, अवान्तरभेदाः भवन्ति। अस्तु अस्तु अस्तु, मौलिकभेदः अस्ति। आमामाम्, धन्यवादः महोदय, बहु धन्यवादः। तर्हि अस्माकम् अग्रिमकक्षाः बुधवासरे भविष्यति वा अथवा श्वः भविष्यति? न, भवतां प्रश्नादिकं दृष्ट्वा वयं कदा कक्षां स्वीकुर्मः इति निश्चेतुं शक्नुमः। यदि भवतां प्रश्नाः न सन्ति तर्हि श्वः कक्षायाः अपेक्षा नास्ति। भवद्भिः सर्वे विषयाः अवगताः, प्रश्नाः न सन्ति इत्युक्तौ कक्षायाः अपेक्षा नास्ति। प्रश्नाः सन्ति, सन्देहाः सन्ति, प्रष्टव्यमस्ति इत्युक्ते कक्षा अपेक्षिता। तत्सर्वम् आगन्तॄणां मम विचारे पठनस्य कृते किञ्चित् समयं प्रयोजनीयं। तर्हि यदि बुधवासरे कर्तुं शक्यते तर्हि सम्यक् भविष्यति। अथवा श्वः अपि भवितुं शक्यते। आमामाम्, यतः एतत् सर्वं बहुवारं पठनीयम्। एकवारं पठनेन, द्विवारं पठनेन इमे श्लोकाः बुद्धौ न भवन्ति। न्यूनातिन्यूनं 15 वारं 20 वारं पठ्यन्ते चेदेव आगच्छन्ति इति वक्तुं न शक्नुमः। परन्तु न्यूनातिन्यूनं पठनीयम्। अतः आरम्भादेव अस्माभिः दृष्टम्। अतः प्रायः एतावत्पर्यन्तम् अस्माभिः नाम 15 वारं तु पठितं। नाम सम्पूर्णायाः शिक्षायास्तावत् एकवारमेव अभ्यासः अभूत्। अतः श्वः परश्वः भवति चेदेव इतोपि अभ्यासः। भवतां सन्देहादिकमपि प्रष्टुं शक्नुवन्ति। चिन्तयन्तु, सर्वप्रथमं चिन्तनस्य अपेक्षा अस्ति। महोदय, एकस्यां कक्षायां यदि केवलं पारायणं कारयितुं शक्या चेत् श्वः तदेव कुर्मः। श्वः प्रश्नाः भवन्ति चेत् प्रश्नानां समाधानं उत्तरादिकं भवति, नो चेत् केवलं पारायणम्। अतः सर्वे श्लोकाः सम्पन्नाः, अतः केवलं पारायणमेव भवति। श्वः परश्वः अपि भवतां सन्देहाः सन्ति तर्हि चिन्तनादिकं भवति, नो चेत् केवलं पारायणं। परन्तु एकः एव अथवा एका वा पारायणं न कुर्यात्। अत्र यावन्तः आगताः सर्वेपि कुर्युः। नाम
दशश्लोकाः इदानीम् एकेन 10 श्लोकाः पठिताः इत्युक्तौ अपरेण 11 श्लोकात् पुनः 20 श्लोकं यावत् अनन्तरं 30 श्लोकं यावत् एवं परस्पर विनिमयः भवेत्। एवं तर्हि सर्वेषाम् अवसरो भवति। एकेनैव पठ्यते तर्हि एकः पठति अन्ये सर्वे शृण्वन्ति तत्र ते मौनिनः भवन्ति इति कष्टं भवति। नाम तेषाम् इन्वाल्व्मेण्ट् न भवति, सर्वेषाम् इन्वाल्व्मेण्ट् भवेत्। अतः श्वः परश्वः तथैव भवतां प्रश्नादिकम् अस्ति चेदपि भवन्तः प्रष्टुं शक्नुवन्ति एव, तत्र चिन्ता एव नास्ति। अन्यथा केवलं पारायण अभ्यासः। महोदय, परीक्षायाः सैम्पल् प्रश्नाः सन्ति चेत् स्वल्प एकम् उदाहरणम् उक्तम्। इदानीम् अयं श्लोकः आगतः स्यात्, अनुस्वारे विवृत्यान्तु विरामे चाक्षरद्वये इति श्लोकः आगतः, अस्य विवरणं कर्तव्यम् इत्युक्ते कथं क्रियते इति चिन्तनीयम्। श्लोकः सम्पूर्णतया न दीयते, अनुस्वारे इति दीयते, वकारयोः इति दीयते, मध्ये सर्वत्रापि नाम बिन्दूनि स्थाप्यन्ते। भवद्भिः तत्र रिक्तबिन्दूनां स्थाने श्लोकः लेखनीयः। तत्रैव स्थाने इति नास्ति, अधः अपि लेखितुं शक्नुवन्ति, परन्तु श्लोकः पूरणीयः इत्येव तात्पर्यम्। अस्माकम् उत्तराणि आङ्ग्लेयभाषायां वा संस्कृतभाषायां? भवताम् इच्छा। आङ्ग्लभाषा, हिन्दीभाषा, संस्कृतभाषा तिसृषु भाषासु भवन्तः लेखितुं शक्नुवन्ति। अथवा सम्मेलनेन लिखन्ति इत्युक्ते तथैव लिखन्तु, चिन्ता कापि नास्ति। परन्तु विषयप्रतिपादनं सम्यक् भवेत् इत्येव मम तात्पर्यम्। यावान् विषयः भवद्भिः ज्ञातः तावान् सर्वोपि विषयः लेखनीयः। परीक्षा प्रायः तु 10 दिनानाम् अनन्तरमेव भविष्यति। इतोपि भवताम् अवगमने वा कुत्रचित् भ्रान्तिः वा किमपि वा अस्ति तर्हि भवन्तः पुनः प्रष्टुं शक्नुवन्ति, वयं द्रष्टुं शक्नुमः। तत्र कक्षास्वीकारे कष्टं किमपि नास्ति, परन्तु भवद्भिः पृच्छ्यते चेदेव, सन्देहादिकं पृच्छ्यते चेदेव प्रयोजनं, नो चेत् किमपि प्रयोजनं नास्ति। भवन्तः तद्दृष्ट्वा एव चिन्तयन्तु। विषयप्रतिपादनमेव अपेक्षितम्। अत्र श्लोके पदानाम् अन्वयः कथं, अस्य पदस्य अर्थः कः इत्यादिकं प्रायः मया न पृच्छ्यते, विषयः एव सम्पूर्णतया पृच्छ्यते। तदनुसारेणेव चिन्तयन्तु। इतोपि समयः अस्ति, यदि कक्ष्याः इतोपि अपेक्षिताः इत्युक्ते कक्ष्या स्वीकुर्मः, तत्र समस्या कापि नास्ति।